सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। ज्ञानी नाम कश्चन तरुणः विद्याभ्यासं समाप्य देशे प्रवासं कृत्वा विदेशान् अपि गत्वा प्रत्यागतवान्। सर्वत्र तस्य समादरः आसीत्। अतः सः आत्मानं महाज्ञानिनम् अमन्यत। मादृशः महाविद्वान् अन्यः नास्ति इति तस्य गर्वः आसीत्। अतः यः यः दृश्येत् तं सः पृच्छति स्म, मत्समः विद्वान् भवता कोऽपि किं दृष्टः इति। तदीयः अयं व्यवहारः भगवता बुद्धेन अपि श्रुतः। सः पण्डितवेषं धृत्वा युवकस्य समीपम् आगतवान्। सः युवकः एतं दृष्ट्वा पृष्टवान्, भोः कः भवान्? देहस्य मनसः च विषये यस्य पूर्णः अधिकारः स्यात् तादृशः कश्चन सामान्यः जनः अहम् इति विनयेन अवदत् पण्डितवेषधारी बुद्धः। मनसः शरीरस्य विषये अधिकारः नाम कः? यः पराधीनः न स्यात् तस्य सर्वव्यापी एतदृशः अधिकारः भवितुम् अर्हेतु एव ननु? युवकः पृष्टवान्। तदा पण्डितवेषधारी बुद्धः विवृतवान्, यथा कुम्भकारः घटं निर्माति, नाविकः नौकां चालयति, धनुर्धारी बाणं प्रयुङ्क्ते, गायकः गायति, वादकः वाद्यं वादयति, विद्वान् वादं करोति, तद्वदेव ज्ञानी आत्मनः शासनं करोति। विद्वान् वादं करोति, ज्ञानी आत्मशासनं करोति इति अंशः तरुणे परिणामम् अजनयत्। सः पुनः अपृच्छत्, आर्य, ज्ञानी आत्मशासनं कथं करोति इति। जनैः स्तुतिवर्णनं क्रियेत् चेदपि, निन्दाप्रहारः क्रियेत् चेदपि ज्ञानी शान्ततया अविकारः तिष्ठति। सः सर्वदा सदाचारं, दयां, विश्वप्रेम च चिन्तयति इत्यतः प्रशंसा निन्दा वा तस्मिन् विकारं जनयितुं नार्हति। अतः एव तस्य अन्तरङ्गे शान्तिद्वारा सर्वदा प्रवहति। एतत् श्रुत्वा सः युवकः पण्डितवेषधारिणः बुद्धस्य पादौ गृहीत्वा अवदत्, महात्मन्, ज्ञानी कः इति मया अद्य ज्ञातम्। मिथ्याभिमानेन अहं गर्वोन्मत्तः आसम्। अद्य मया स्वस्वरूपज्ञानं प्राप्तम् इति।